हरिः ओम्। नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 22तमं दिनम्। द्वितीयाध्यायस्य 16 श्लोकः। नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः। अत्र पदच्छेदः। न असतः विद्यते भावः न भावः विद्यते न अभावः विद्यते ततः उभयोः अपि दृष्टः अन्तः तु अनयोः तत्त्वदर्शिभिः। पदार्थं पश्यामः। अत्र वस्तुतः विद्यते इत्येतत् क्रियापदम् अस्ति इत्यस्मिन् अर्थे तत्र विद्यते इति क्रियापदम्। तथा अग्रे अत्र भावः अभावः, अत्रापि भावः इत्येतत् अस् धातोः भावार्थे घञ् प्रत्ययः। अत्र अस्तित्वम् अथवा वर्तते अथवा वर्तमानस्य भावना अत्र उच्यते। सो एक्सिस्टेन्स् इस् भावः, नान् एक्सिस्टेन्स् इस् अभावः। तत्त्वदर्शिभिः, अत्र तत्त्वदर्शिन् इति प्रातिपदिकम्। अत्र तत्त्वज्ञानं यस्य अस्ति अथवा तत्त्वं यः पश्यति सः तत्त्वदर्शी इति उच्यते। अत्र बहुवचने तृतीया बहुवचने तत्त्वदर्शिभिः इति उच्यते। इत्युक्ते ज्ञानवन्तः अथवा आत्मज्ञानवद्भिः इति तृतीया बहुवचने। पुनः अत्र सत् अनन्तरम् असत् इति पदद्वयं दृश्यते। अत्र सत् इत्येतत् पुनः अस् धातोः शत्रुप्रत्ययान्तरूपं। यथा गच्छति इत्यस्य गच्छत् इति रूपं, तथा अस्ति इत्यस्य सत् इति रूपम्। एतत् प्रातिपदिकं। तस्य पुनः त्रिषु लिङ्गेषु सन् सति सत् इति रूपाणि। यथा गच्छति इत्यस्य गच्छत् इति प्रातिपदिकं शत्रान्तप्रातिपदिकं, तस्य पुनः गच्छन् गच्छन्ति गच्छत् इति रूपाणि। अत्र बालकः गच्छन्, बालिका गच्छन्ति, जलं गच्छत् अथवा यानं गच्छत्। तथा अत्र सन् सति सत् इति रूपाणि। पुनः तस्य षष्ठी एकवचनान्तरूपं सतः इति अर्थः भावः अत्र। पुनः तस्य ञै समासे कृते असतः इत्युक्ते असत् इति मूलरूपं, सत् असत् इति मूलरूपं। तत्र तयोः षष्ठीरूपे अत्र असतः सतः इति रूपे भवतः प्रथमं। पुनः अत्र सत् शब्दस्य अर्थः यद् अस्ति तत् सत्। यथा गच्छत् अथवा गच्छन् इत्यस्य कः अर्थः, यः गच्छति सः गच्छन्। तथा अत्र यद् अस्ति तत् सत्, यद् नास्ति तद् असत्। सो तथा अर्थः अत्र भवति। सो अत्र अयमेव शब्दः तत्र सच्चिदानन्द इत्यत्र सच्चित् आनन्दः इत्यत्रापि सत् शब्दः दृश्यते। अत्र स एव शब्दः अत्रापि प्रयुक्तः इति ज्ञातव्यम्। अतः अत्र व्याकरणदृष्ट्या अत्र अर्थः सरलः भवति। अतः सत् इति शत्रान्तं रूपं, यद् अस्ति तत् सत्, यः अस्ति सः सन्, या अस्ति सा सति इति प्रयोगः प्रथमम्। इत्युक्ते one which is existing is sat, one which does not exist is asat, or one which is present or does not present, whatever it is. So यद् अस्ति तत् सत्, यद् नास्ति तत् असत्। सो तथा अत्र अर्थः भवति। अस्तु, अग्रे अन्वयं पश्यामश्चेत् तत्र वस्तुतः त्रीणि वाक्यानि सन्ति। अत्र प्रथमम् अत्र विद्यते, न विद्यते इति क्रियापदं। न विद्यते, न अस्ति, नास्ति इति अर्थः। अत्र असतः भावः न विद्यते। अत्र असत् यद् नास्ति तस्य भावः नास्ति। सो असतः इत्युक्ते यद् नास्ति तस्य इति अर्थः।
यद् नास्ति तस्य भावः अपि नास्ति। पुनः सतः अभावः न विद्यते। सतः नाम यद् अस्ति तस्य अभावः अपि नास्ति। अत्र मया अपि इति योज्यते, परन्तु वस्तुतः तत्र अपि इति नास्ति। अतः यद् नास्ति तस्य भावः नास्ति, यदस्ति तस्य अभावः नास्ति। इत्युक्ते यद् नास्ति तस्य भावः नास्ति इत्युक्ते यद् नास्ति तद् नास्ति इत्येव अर्थः तत्र। यद् नास्ति तद् नास्ति एव। पुनः सतः अभावः न विद्यते। यदस्ति तस्य अभावः नास्ति इत्युक्ते तस्य भावः अस्ति। अतः यदस्ति तद् अस्ति एव। यद् नास्ति तद् नास्ति, यदस्ति तदस्ति। सरलः अर्थः। अग्रे तृतीये वाक्ये अनयोः उभयोः अपि अन्तः तत्त्वदर्शिभिः दृष्टः। इट्स् अ वेरी सिम्पलर सेंटेन्स। अनयोः उभयोः, कयोः उभयोः, अत्र प्रथमम् असत् इति विषयः प्रथमे वर्तते, द्वितीयस्थाने सत् इति विषयः वर्तते। अतः सत् असत् इत्यनयोः उभयोः अपि अन्तः इत्युक्ते तस्य स्वरूपम् अथवा तस्य तत्र तात्पर्यम् इति अर्थः। तत्र अन्तः इत्यनेन तद् के जानन्ति, तत्त्वदर्शिनः तद् जानन्ति। तद् उभयोः अनयोः अपि अन्तं तत्त्वदर्शिनः जानन्ति अथवा ज्ञातवन्तः। दृष्टः इति भूतकाले, अतः ते ज्ञातवन्तः इति अत्र भावना। अतः अत्र किम् उच्यते, यदि वयमपि तत्त्वदर्शिनः भवितुमिच्छामः, वयमपि यदि अनयोः द्वयोः अपि स्वरूपं वयम् अथवा अर्थं तात्पर्यं ज्ञास्यामः चेत् वयमपि तत्त्वदर्शिनः भवामः इति तत्र तात्पर्यम्। अस्तु, सो अयं सरलः अर्थः। इट्स् वेरी सिम्पलर meaning says that one which does not exist doesn't have existence. One which exists, it doesn't have non-existence. That's a little meaning. If you fine tune the meaning a bit, one which does not exist doesn't exist. One which exists, it exists always. So तथा अर्थः भवति। चित् अग्रे गच्छामः। इदानीम् अत्र विषयः कः इत्युक्ते, वस्तुतः भगवता किम् उक्तम्, असत् सत् अनयोः भावः तत्त्वदर्शिभिः दृष्टः इति उक्तम्। परन्तु भगवता तत्र किं सत्, तत्र किम् असत् इत्येतत् न उक्तम्। अस्तु वा? सत् नाम यदस्ति तत् सत्, यद् नास्ति तद् असत्। एतद्वयं ये जानन्ति ते तत्त्वदर्शिनः इत्येव अत्र श्लोकस्य अर्थः। परन्तु तत्र सत् किम् असत् किम् इत्येतत् तत्र न उक्तम्। सो देयर इस् अ गैप इन द मिडिल। सो तत्र एव तत्र व्याख्याकर्तॄणां तत्र सहायता भवति। ते तत्र सत् नाम किम्, असत् नाम किम् इत्येतत् ते तत्र वर्णयन्ति। अत्र प्रथमं सत् असतोः अवगमनात् पूर्वम् अत्र प्रथमं वयं वर्गीकर्तुं प्रयत्नं कुर्मः। सत् अनन्तरम् असत्। यथा वयं पूर्वं नित्यम् अनित्यम् इत्यस्य विभागं कृतवन्तः, तथैव इदानीं सत् असत् इत्यत्र विभागं कुर्मः। अत्र सामान्यतया कथं विभागः क्रियते, सामान्य बुद्धिज्ञानेन सत् नाम यद्यद् अस्मान् परितः वर्तते तत्सर्वं सत् इति वयं कुर्मः। यद्यद् नास्ति तत्सर्वम् असत् इति कुर्मः खलु। यद्यद् अस्माकम् इन्द्रियैः गृह्यते अथवा इन्द्रियैः अनुभवयोग्यं भवति तत्सर्वं सत् इति भवति। यद्यद् इन्द्रियानुभव अयोग्यत्वं यस्य भवति तद् असत् इति वयं वदामः। वस्तुतः उदाहरणं पुस्तकम् अस्ति चेत् पुस्तकं सत् अस्ति। दट्स् अ ग्रामर्, दट्स् व्हाट ग्रामर् सेस्। पुस्तकम् अस्ति, पुस्तकं सत्। बालकः गच्छन्, तथा पुस्तकं सत्। जलं सत्, तथा वयं वदामः। पुनः यदि यानं नास्ति, यानम् असत्, तथा वयं अग्रे वदामः। पुस्तकम् असत्, पुस्तकं नास्ति इत्यत्र पुस्तकम् असत् इति वदामः। किमर्थं वयं पुस्तकम् अस्ति इति वयं वदामः? तत् पुस्तकम् अस्माभिः
अनुभूयते नाम तद् द्रष्टुं शक्यते अस्माभिः अस्माकम् इन्द्रियैः तस्य ग्रहणं शक्यते तस्य अनुभवः अस्मासु अस्ति अतः तत्र तत् सत् इति वयम् अङ्गीकुर्मः बेसिकली वट् एवर् वी कम् अक्रास् एव्रिथिङ्ग् इस् सत् सो यद्यद् अनुभूय शक्यं नास्ति तत्सर्वम् असत् इत्येव सामान्यविभागः इत्युक्ते अत्र यद्यद् अनुभूय शक्यं नास्ति इत्युक्ते तत्र उदाहरणं मम पुरतः इदानीं यानं नास्ति चेत् तद् यानम् असत् इति वयं वदामः अथवा एतत् सरल उदाहरणम् इतोपि किञ्चित् दीर्घतया वक्तव्यं चेत् उदाहरणार्थं शशशृङ्गम् इति उच्यते शशस्य शृङ्गं न केनापि दृष्टम् अत्र शशस्य शृङ्गमेव न भवति वस्तुतः परन्तु शशशृङ्गम् इत्येतत् असत् इति उच्यते सामान्यज्ञानेन किमर्थं तत् कुत्रापि नास्ति कुत्रापि शशस्य शृङ्गं न दृश्यते एव अतः शशशृङ्गम् इति असत् इति उच्यते पुनः आकाशकुसुमम् इत्यपि असत् इति उच्यते अतः यद्यद् अस्माभिः न अनुभूयते अनुभवयोग्यत्वं यस्य वर्तते तत् असत् इति वयं वदामः एवं वयं भगवान् इति स्वीकुर्मः चेदपि अथवा ब्रह्म भगवान् आत्मा इत्यत्रापि तेषाम् अनुभवः न शक्यते अस्माकम् इन्द्रियैः इति कारणेन ते सर्वे अपि असन्तः भवन्ति इत्युक्ते तदपि असत् इत्येव ते अङ्गीकुर्वन्ति सामान्यजनैः तथैव तादृशभावः एव तत्र भवति परन्तु एतत्तु शास्त्रविरुद्धं वर्तते वस्तुतः शास्त्रे किम् उच्यते अत्र अद्वैत अनुगुणं तत्र एतत् सर्वमपि मिथ्या इति उच्यते आत्मा नित्यः इति उच्यते परन्तु अत्र आत्मा अथवा ब्रह्म इत्येतत् सत् असत् भवति लोके परन्तु सत् इत्यत्र यद्यद् अस्मान् परितः यद्यद् अस्ति तत्सर्वं सत् भवति अत्र विरुद्धं दृश्यते अतः अत्र सत् असतोः सम्यक् विभागं कर्तुं तत्र ज्ञानम् अपेक्षितं भवति अतः अत्र शास्त्रे किमुच्यते सद् असतोः विभागः अनुभवद्वारा न करणीयः ज्ञानेन अथवा शास्त्रज्ञानेन अयं विभागः करणीयः तं विभागं तथा कृत्वा ततः परं तत्र श्लोकस्य अर्थः अवगन्तव्यः इति तत्र उच्यते अस्तु इदानीं किञ्चित् अग्रे गच्छामः ततः परं शास्त्रप्रवेशात् पूर्वम् इतोपि एकम् उदाहरणं वयं स्वीकुर्मः एकम् उदाहरणमस्ति पूर्वम् अस्माभिः चिन्तितं तद् कथमिति चेत् रज्जुः अस्ति कदाचित् रज्ज्वां सर्पदर्शनं भवति यथा अल्पप्रकाशितस्थले यदि रज्जुः काचित् भवति तद् झटिति दृष्ट्वा तद् सः सर्पः इति वयं चिन्तयामः वस्तुतः तत्र विद्यमाना तु रज्जुरेव परन्तु रज्जुस्थाने सर्पज्ञानं तत्र भवति अत्र सामान्यज्ञानेन अत्र सदसद् विभागः कथं क्रियते इति चिन्तयामः अत्र यावत् पर्यन्तं तत्र सर्पः दृश्यते तदानीं सः सर्पः सत् भवति तत्र रज्जुः असत् भवति परन्तु यदा तत्र रज्जुः तत्र सर्पः नास्ति रज्जुरेव अस्ति इति यदा ज्ञानं भवति तदानीं तत्र परिवर्तनं भवति तत्र रज्जुः सत् भवति इत्युक्ते सती भवति सर्पः असन् भवति अवगम्यते इति मन्ये so there is interchange happens so till the moment you see this snake the snake will be sat and the rajju the rope will be asat the moment you realize that is a rope then the position changes the rope becomes sat and the sarpa becomes asat okay so tathaiva samanya vibhagah kriyate अत्र शास्त्रे किम् उच्यते इति चेत् तत्र शास्त्रे सत् असतोः लक्षणम् उच्यते कीदृशलक्षणम् इति पृच्छामश्चेत् सत् नाम यद् नित्यं वर्तते तथा यद् स्वतन्त्रं वर्तते तत् सत् तस्य विपरीतमिदस्ति तद् असत् इत्युक्ते यद् नित्यम् अस्ति तथा स्वतन्त्रमपि अस्ति तत् सत् तथा
यद् अनित्यं वा अथवा अस्वतन्त्रं वा तन्नाम यत् परतन्त्रं वर्तते तद् असत् इति शास्त्रस्य विभागः। अवगम्यते इति मन्ये। इदानीम् अत्र पूर्वम् अस्माभिः दृष्टं नित्यस्य लक्षणं किम् इति अस्माभिः पूर्वं दृष्टं। नित्यं नाम अनादि अनन्तं शाश्वतम् इति दृष्टम्। इत्युक्ते in short, in a different way, anadi anantam means यद् त्रिषु कालेषु अपि भवति तद् अनादि अनन्तम् इत्युक्ते तद् नित्यम्। तथा त्रिषु कालेषु अपि यत् निर्विकारं दृश्यते, निर्विकारं भवति तद् नित्यम्। इत्युक्ते नित्यं means one which is there in all three kalas plus which doesn't transform. So यत् त्रिषु कालेषु अपि भवति तथा यद् निर्विकारं भवति, यस्य विकारः कदापि क्वापि न जायते तद् नित्यम् इति उच्यते। अनित्यं नाम अत्र त्रिषु कालेषु अपि न भवति, प्रायशः वर्तमाने भवति, भूते वा भविष्यति वा तद् न भवति, अथवा यस्मिन् कस्मिन्नपि एकस्मिन् एव काले यदा तद् भवति तद् तथैव यस्य विकारः जायते तद् वस्तुतः अनित्यम् इति उच्यते। सो एतद् अनित्यम्। अतः इदानीं तत्र सर्प रज्जु इति एतत् स्वीकुर्मश्चेत् तत्र कथं भवति इति पृच्छामः चेत् तत्र वस्तुतः रज्जुः एव अस्ति, मध्ये कदाचित् केनचित् तत्र सर्पः दृष्टः। अतः सर्पदर्शनात् पूर्वम् अथवा सर्पदर्शनात् परं तत्र रज्जुः एव अस्ति। सर्पदर्शनसमये तत्र सर्पः दृष्टः, परन्तु वस्तुतः तत्र रज्जुः अपि तत्र अस्ति एव। अतः सर्पदर्शनस्य अपेक्षया सर्पदर्शनात् पूर्वं तथा सर्पदर्शनसमये तथा सर्पदर्शनात् परं च तत्र रज्जुः एव अस्ति। अतः तत्र त्रिषु कालेषु अपि तत्र इत्युक्ते सर्पस्य अपेक्षया त्रिषु कालेषु अपि तत्र रज्जुः अस्ति एव। तथा सा रज्जुः तस्याः रज्ज्वाः तत्र विकारः अपि न जायते, अतः सा रज्जुः नित्या भवति। अवगम्यते इति मन्ये। तथैव सर्पं स्वीकुर्मश्चेत् स सर्पः त्रिषु कालेषु न भवति। यदा तत्र ज्ञानं भवति सर्पः नश्यति। तत्र ज्ञानात् परं तत्र सर्पः न दृश्यते, तत्र रज्जुः एव दृश्यते। अतः तत्र त्रिषु कालेषु न भवति इति कारणेन तत् अनित्यं भवति। अवगम्यते इति मन्ये। तथैव तत्र सर्पस्य आधारः तत्र रज्जुः एव भवति। यदि तत्र रज्जुः एव नास्ति इति चिन्तयामः तर्हि केनापि तत्र सर्पः दृश्यते वा? नैव दृश्यते। अत्र रज्जु तत्र रज्ज्वाः सत्त्वात् एव तत्र सर्पः दृष्टः। यदि रज्जुः एव नास्ति इति चिन्तयामः चेत् तत्र किमपि नास्ति, साक्षात् तत्र सर्पः अस्ति केनापि न उच्यते। अतः किं भवति? सर्पः रज्ज्वाधीनं भवति, परन्तु रज्जुः स्वयं तिष्ठति। अत्र रज्ज्वोः अथवा रज्ज्वाः तत्र न कोऽपि आधारः अपेक्षितः, परन्तु सर्पस्य आधारः रज्जुः भवति। एतद् अवगम्यते इति मन्ये। So to see a sarpa, we need a rope, but without rope, the snake cannot be seen. So that means the snake depends on the rope, but the rope doesn't depend on the snake. तत्र रज्जुज्ञानं तु सर्पज्ञानात् न भवति। रज्जुज्ञानं स्वयं भवति। यदि सर्पः नास्ति इति भवति तदानीं रज्जुज्ञानं स्वयं तत्र प्रकाशितं भवति। सो अत्र पश्यामः चेत् तत्र रज्जुः स्वतन्त्रः अस्ति, सर्पः परतन्त्रः वर्तते। यदि रज्जुः न भवति तत्र सर्पः अपि न भवति। सो अतः पश्यामः चेत् रज्जुः नित्या अस्ति, स्वतन्त्रा अस्ति, अतः रज्जुः सती भवति।
अतः रज्जुः इत्येतत् सत् भवति। तथैव सर्पं स्वीकुर्मश्चेत् सर्पः अनित्यः भवति, यथा त्रिषु कालेषु न भवति, परतन्त्रः भवति, अतः सर्पः इत्येतत् तु असत् भवति। अवगम्यते इति मन्ये। सो कदा असत् सत् भवति? सर्वदा सत् असत् एव भवति, तत्र परिवर्तनं न भवति। अत्र सामान्यबुद्ध्या तत्र परिवर्तनं भवति, परन्तु अत्र तु रज्जुः सर्वदा भवति, अतः तत् सर्वदा असत् एव। सर्पः कदापि न भवति, अतः मध्ये कस्मिंश्चित् काले एव भवति इति कारणे अतः अनित्यत्वात् तद् सर्वदा असत् एव भवति। एतद् अवगतम् इति मन्ये। अत्र इतोपि किञ्चित् अग्रे गच्छामश्चेत् सामान्यदृष्ट्या सत् नाम यदस्ति तत् सत्, यद् नास्ति तद् असत्। अत्र यद् नास्ति इत्यत्र सशशृङ्गवत् यद् अस्मिन् लोके कुत्रापि न दृश्यते तद् वस्तुतः असत्, तत्र प्रश्नः एव नास्ति। So the Shashashringam, like the such objects, it never exists in the world, or it cannot be witnessed anywhere. So without any doubt, it is asat. So these kinds of asats are actually called as atyanta asat. Iti uchyate. Atyanta asat nama yad naiva bhavati tad atyanta asat. But yet asti iva bhasate parantu vichare krite tu तद् नास्ति। उदाहरणम् अत्र सर्पः। यत् नित्यमस्ति तद् रज्जुः तत्र सद् भवति, तत्र प्रश्नः नास्ति। परन्तु मध्ये सर्पः कीदृशः वर्तते? प्रथमम् अस्ति इव भासते, परन्तु यदि विचारं कुर्मः चेत्, ज्ञानेन विचारं कुर्मः चेत्, विचारे कृते तु सर्पः अदृष्टः भवति, सर्पः न भवति। एतादृश भावः यत्र विद्यते तदेव मिथ्या इति शास्त्रे उच्यते। मिथ्यायाः लक्षणम् अथवा विवरणं कथं दीयते? यद् अस्ति इव भासते, परन्तु विचारे कृते तु तत् वस्तुतः नास्ति, सा एव मिथ्या इति उच्यते। अत्र शास्त्रदृष्ट्या अत्र असत् असतोः सदसतोः लक्षणं विचारयामः चेत् तत्र मिथ्या अपि असत् इत्येव भवति। अतः सत् नाम यद् नित्यं स्वतन्त्रं तत् सत् भवति, यद् अत्यन्त असत् भवति तदपि असत् भवति, तथा यद् अनित्यं यद् परतन्त्रं वर्तते तन्नाम मिथ्या तदपि असत् भवति। इदानीं रज्जु सर्पयोः उदाहरणं दृष्टवन्तः, तथैव इतोपि उदाहरणद्वयं वयं पश्यामः। एकम् उदाहरणं, तरङ्गः अस्ति, समुद्रः अस्ति इति चिन्तयामः, जलमपि अस्ति इति चिन्तयामः। तत्र तरङ्गजननस्य कारणं किम् इति पृच्छामश्चेत् जलमेव। अत्र जलं नास्ति चेत्, यथा रज्जुः नास्ति चेत् सर्पः न दृश्यते, तथा जलं नास्ति चेत् तत्र तरङ्गः एव न भवति, अथवा यत्र जलं नास्ति तत्र समुद्रः एव न भवति। अतः तत्र वस्तुतः तरङ्गस्य कारणं जलं, तथैव समुद्रस्य अपि कारणं जलम्। एतद् अवगम्यते इति मन्ये। यदि कारणं नाम तद्विहाय एतत् न भवति, तदेव अस्य सत्त्वस्य आधारः इति वक्तुं शक्नुमः। अतः तरङ्गः जलं विना तरङ्गः न भवति, तथा समुद्रः अपि न भवति। अत्र वदामश्चेत् अत्र एतादृशसम्बन्धः यत्र भवति स एव भावः कारणकार्यभावः इति उच्यते। अत्र कारणं भवति, कारणस्य कश्चन विकारः भवति, तेन कार्यं सिद्ध्यति। उदाहरणम्, अत्र जलम् अस्ति, जलं कारणम् अस्ति, जलस्य विकारः एव तरङ्गः। इट्स् जस्ट ए डिफरेंट फॉर्म ऑफ वाटर इज द वेव। तथा जलस्य
अपरः विकारः एव समुद्रः। अतः जलं कारणमस्ति, तस्य कारणस्य कश्चन विकारः अथवा विकारः एव तत्र विकारेण एव तत्र कार्यं भवति। अत्र पश्यामः चेत् जलं कारणं, जलस्य विकारः भवति, अतः तरङ्गः उद्भवति, अत्र तरङ्गः कार्यः भवति। अतः जलं कारणं, तरङ्गः कार्यः, जलं कारणं, समुद्रः कार्यः, अतः तत्र कारणकार्यभावः वर्तते। तथैव रज्जुः अस्ति, सर्पः अस्ति, तत्रापि रज्जुः कारणं भवति, सर्पः कार्यः भवति। तत्र कारणस्य विकारः एव वस्तुतः तत्र कार्यः भवति, रज्जुः सर्पः। तत्र रज्ज्वाः विकारः, बुद्धिविकारः तत्र जायते, तेन तत्र सर्पः अस्ति इति सर्पः एव तत्र भासते। वस्तुतः तत्र सूक्ष्मदृष्ट्या पश्यामश्चेत् तत्र वस्तुतः कारणमेव अस्ति, कार्यं तु तद् नामरूपं वर्तते. So it just appears like a sarpa, similar to jalam and taranga. If you take, it appears like a taranga, but if you inquire it detailedly, it is just a water. तत्र केवलं नामरूपमेव विद्यते, वस्तुतः तत्र कारणं तु जलमेव, तत्र भिन्नरीत्या तत्र तस्य स्वरूपम् अस्ति तावदेव, अतः तत्र भिन्ननामरूपं भवति तरङ्गः इति अवगम्यते इति मन्ये प्रथमम्। अतः यत्र यत्र कारणकार्यभावः वर्तते तत्र सर्वत्र कार्यम् असत् भवति, कारणं सत् भवति. So wherever you see this relation of karanam and karyam, the karanam generally becomes sat and karyam becomes asat. Kimartham? Sarvada karyam karanadhinam bhavati, karanam tu swatantaram bhavati. तथैव कारणं नित्यं भवति, कार्यस्य अपेक्षा कारणं नित्यं भवति। कार्यात् पूर्वं तथा कार्यात् परमपि कारणं नित्यं तत्र वर्तते इति कारणेन कारणं सत् भवति, कार्यम् असत् भवति। यथा जलं तरङ्गात् पूर्वं तथा परमपि जलं तत्र भवत्येव, मध्ये जलस्य विकारः तत्र जायते, केनचित् विकारेण तत्र तरङ्गः जायते, अतः तरङ्गः अनित्यः वर्तते, अतः तद् असत्, यथा अत्र तरङ्गः असन् भवति, तद् जलं तु सत् भवति। एतत् अवगतं वा? अग्रे इतोपि एकम् उदाहरणं पश्यामः। अत्र विकारः इत्यस्य अर्थः अत्र अवगम्यते इति मन्ये। विकारः मीन्स् इट्स् जस्ट् ए ट्रान्स्फार्मेशन् आफ् सम्थिङ्ग् टु सम्थिङ्ग् एल्स्। तथैव इतोपि एकम् उदाहरणं पश्यामः चेत् स्वर्णं तथा आभरणम् इति स्वीकुर्मः चेत् तत्रापि अयमेव भावः। अत्र वस्तुतः आभरणं तु नामरूपम्, आभरणं नामरूपं तथा तद् कार्यं, परन्तु तत्र कारणं तु स्वर्णमेव, स्वर्णस्य विकारः एव तत्र आभरणं। वस्तुतः तत्र आभरणात् पूर्वं तथा परं च तत्र स्वर्णमेव तत्र वर्तते, अतः स्वर्णं तु तत्र सद् भवति, आभरणं तु तत्र असद् भवति। इतोपि एकम् उदाहरणं, शास्त्रे दृश्यमानम् उदाहरणम् इति वदामश्चेत् घटस्य उदाहरणं दृश्यते। अत्र घटः अस्ति, घटः कुतः भवति? मृदः घटः भवति, अतः मृत् कारणं भवति, तत्र मृदः विकारः एव तत्र घटः। अत्र घटः इत्येतत् तत्र कार्यः भवति। तत्रापि घटात् पूर्वं परं च त्रिषु कालेषु तत्र विद्यमानं तु एतत्तु मृदेव तत्र वर्तते, परन्तु घटः मध्ये कस्मिंश्चित् काले तत्र घटः तस्य रूपं तु घटः एव घटः भवति, परन्तु वस्तुतः तद् पुनः मृदेव भवति अग्रे, अतः घटः असन् पुनः मृत् तु सत् भवति। अतः अत्र यत्र यत्र कारणकार्यभावः भवति तत्र सर्वत्रापि कारणं सत् भवति, कार्यम् असत् भवति इति ज्ञेयम्।
आत्मा अत्र सत् भवति वा असत् भवति वा इत्युक्ते अत्र आत्मा सन् भवति वा असन् भवति वा इति पृच्छामश्चेत् तत्र कथं वयं विभागं कुर्मः? प्रथमम्, आत्मा नित्यः इति अस्माभिः पूर्वमेव ज्ञातं। कथं? न त्वेवाहं जातुनासम् इत्यनेन तत्र अहं पूर्वमपि आसम्, अधुनापि अस्मि, अग्रे अपि भविष्यामि इति त्रिषु कालेषु अहम् अस्मि। अहं नाम अत्र आत्मा, आत्मा अस्ति इति तत्र निरूपितम्। पुनः अग्रिमश्लोके देहिनो अस्मिन् यथा देहे कौमारं यौवनं जरा इत्यनेन कौमारं यौवनं जरा इत्येते भावाः यद्यपि भवन्ति तत्र अहमिति भावना तु तत्र स्थिरं तिष्ठति। तद्वत् आत्मा अपि विभिन्नेषु जन्मसु अपि आत्मा निर्विकारः भवति इति तत्र निरूपितम्। अतः आत्मा नित्यः अस्ति, त्रिषु कालेषु अपि अस्ति, निर्विकारः अस्ति, अतः स आत्मा नित्यः इति साधितम्। पुनः स्वतन्त्रः इत्यत्र उदाहरणं तु एतदेव दीयते। वस्तुतः अत्र अवस्थात्रयं तत्र दर्शितं भवति। अत्र जागरणावस्था, स्वप्नावस्था, सुषुप्तिः इति उच्यते। तत्र पुनः तिसृषु अपि अवस्थासु तत्र आत्मा स्वतन्त्रः भवति इति तत्र अग्रे वयं अग्रिमश्लोकेषु भवति। अतः तत्र किम् उच्यते? पुनः आत्मा स्वतन्त्रः, वस्तुतः अनात्मा एव आत्माधीनं भवति। यतः यदि आत्मा निर्गच्छति तर्हि तत्र शरीरस्य चेतनत्वं न भवति इति कारणेन वस्तुतः अनात्मा एव आत्माधीनं भवति, आत्मा स्वयं तिष्ठति इति तत्र भावना। अतः आत्मा नित्यः अस्ति, स्वतन्त्रः अस्ति इति कारणेन तद् सत् इति उच्यते। इत्युक्ते आत्मा सन् इति उच्यते। पुनः अनात्मा शरीरम् इत्येतत्तु अनित्यं, यतः तद् त्रिषु कालेषु अपि न भवति। कदाचित् तस्य जन्म भवति, तस्य नाशः अपि अग्रे भविष्यति इति कारणेन तद् असत् भवति। अतः अनात्मा असन्, आत्मा सन् इति विभागः तत्र क्रियते। Thank you all for watching this video online. If you have any queries or feedback, please post them in the comment section below. Let us meet in the next session. धन्यवादः।